सूर्यमण्डलस्तोत्रम्। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सर्वितुर्वरेण्यम्। यन्मण्डलं देवगणैर्सुपूजितं विप्रैस्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सर्वितुर्वरेण्यम्। यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सर्वितुर्वरेण्यम्। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सर्वितुर्वरेण्यम्। यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजः सामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सर्वितुर्वरेण्यम्। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्छारणसिद्धसङ्गः यद्योगिनो योगजुषाञ्च सङ्गः पुनातु मां तत्सर्वितुर्वरेण्यम्। यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिह मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सर्वितुर्वरेण्यम्। यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सर्वितुर्वरेण्यम्। यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सर्वितुर्वरेण्यम्। यन्मण्डलं सर्वगतस्य विष्णोरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सर्वितुर्वरेण्यम्। यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सर्वितुर्वरेण्यम्। सूर्यमण्डलसुस्तोत्रं यः पठेत् तत्सरं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे श्रीसूर्यमण्डलस्तोत्रम्।